प्रकृतिमयी नौमि विश्वविकृतिमयी नमः सभायै सर्वेभ्यः प्रणामाः स्वागतम्। महर्षि सांदीपनि राष्ट्रीय वेदविद्या प्रतिष्ठानम् उज्जयिन्याः अनुदानेन उस्मानिया विश्वविद्यालयीय संस्कृत परिषदा आयोज्यमानायां वेदविज्ञान शतव्याख्यान सुममालिकायाम् अद्य 73तमं व्याख्यानं वर्तते। अद्य अत्र अस्मिन् व्याख्याने उपस्थितानां भवतां सर्वेषामपि हार्दं स्वागतं व्याहरामि। अद्यतन व्याख्यातारः सन्ति आचार्य शिवरामभट्टः, अध्यक्षाः संशोधन प्रकाशन विभागः राष्ट्रीय संस्कृत विश्वविद्यालयः तिरुपतितः। एते अत्र आभासीय पटले अस्मान् व्याकरणशास्त्रानुसारं वाक्यविचारः इत्यंशम् उररीकृत्य अस्मान् उद्बोधयितुम् अत्र समुपस्थिताः सन्ति। तेभ्यः संस्कृतपरिषत् पक्षतः हार्दिकं स्वागतं व्याहरामि। महोदय, भवद्भ्यः स्वागतम्। एवमेव अत्र सभायाम् उपस्थितेभ्यः सर्वेभ्यः संस्कृत विद्वद्भ्यः, संस्कृत अनुरागिभ्यः सर्वेभ्यः स्वागतं व्याहरामि। एवं अद्यतन सभायाः अध्यक्षाः सन्ति अस्माकं संस्कृतपरिषत् निर्देशक वर्याः आचार्य के नीलकण्ठ महोदयाः। तेभ्यः स्वागतं व्याहरामि। शिवरामभट्टमहोदयम् उद्दिश्य कानिचन नाम परिचयवाक्यानि। एते महाशयाः व्याकरणशास्त्रे कृतभूरि परिश्रमाः। इतः पूर्वं कविकुलगुरु कालिदास संस्कृत विश्वविद्यालये कार्यं कृत्वा इदानीं संशोधन प्रकाशन विभागः रिसर्च एंड पब्लिकेशन इति कश्चन विभागः वर्तते। तत्र तस्मिन् विभागे अध्यक्षरूपेण कार्यं कुर्वन्तः सन्ति राष्ट्रीय संस्कृत विश्वविद्यालये। एवं एते व्याकरणशास्त्रे कृतभूरि परिश्रमाः वर्तन्ते। एवं एतैः महाशयैः अनेके ग्रन्थाः एवं शोधपत्राणि च लिखितानि सन्ति। एवं एतेषां मुखकमलात् तत्र वाक्यविचारः, यतोहि संस्कृते नाम वाक्यम् अत्यन्तं नाम भाषायां वाक्यस्य प्राधान्यं महत्त्वम् अत्यन्तं वरीवर्ति। अतः वाक्यस्य विचारः भिन्नभिन्नशास्त्रकारैः भिन्नधा कृतमस्ति। तत्र व्याकरणशास्त्रं विशेषतया व्याकरणशास्त्रानुसारं वाक्यविचारः कथम् अस्ति, तत्र व्याकरणशास्त्रज्ञाः वाक्यविचारं कथं कृतवन्तः इत्यमुं विषयम् अधिकृत्य वयम् अद्य ज्ञातुं प्रयत्नं कुर्मः। पुनरेकवारं भवद्भ्यः स्वागतं व्याहरन् व्याख्यानात् पूर्वम् अध्यक्षीयं भाषणं कर्तुम् आचार्यवर्यान् के नीलकण्ठ महोदयान् प्रार्थये। धन्यवादाः संतोष। हरिः ओम् श्री गुरुभ्यो नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्ति शान्ति शान्तिः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। महान् प्रमोदः अद्य भारते संस्कृत व्याकरणशास्त्र विद्वत्सु अन्यतमः अस्माकं सुहृत् प्रोफेसर शिवराम भट्ट अत्र अस्मान् उद्दिश्य व्याकरणशास्त्रानुसारं वाक्यस्य सौष्ठवम् उद्दिश्य वाक्यविचारम् उद्दिश्य बोधयितुम् अत्र सन्नद्धः अस्ति। पुनः एकवारम् अस्माकं सर्वेषां पक्षतः सुहृदे स्वागतं व्याहरामि। यथा अस्माकं संतोषेण आदौ उक्तं यत्
अहमपि इदानीम् उक्तवान् व्याकरणशास्त्रविद्वत्सु अन्यतमः इदानीं भारते। तेनाली परीक्षासु उत्तीर्णता प्राप्तवान् अयम् अस्माकं सुहृत्। व्याकरणशास्त्रे कृतभूरिपरिश्रमः। भवत्सु अनेके जानीयुः हरिनामामृतं व्याकरणम् इति व्याकरणं वर्तते। तं व्याकरणम् उद्दिश्य सुहृद्वरेण संशोधनं कृतम् इति अहं श्रुतवान्। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालये बहुवर्षपर्यन्तं शास्त्रम् अध्याप्य पुनः इदानीं तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालये संशोधन प्रकाश विभागे अध्यक्षतां निर्वहन्ति एते महाशयाः। केवलं शिवराम भट्ट मुखात् एव वयं वाक्यविचारम् उद्दिश्य शृणुमः। यथा प्रतिदिनं वदामि, अत्र अस्माभिः अधिकः समयः न गृह्यते। तत्र वयं किं जानीमः, साहित्यशास्त्रे केवलं वाक्यं स्याद्योग्यताकाङ्क्षा सत्तियुक्तः पदोच्चयः वाक्योच्चयो महावाक्यम् इत्थं वाक्यं द्विधामतम्। एवं केवलं तत्र वाक्यस्य विषये वयं शृणुमः। विविधेषु शास्त्रेषु वाक्यस्य विषये व्युत्पत्तिः एवञ्च स्वरूपञ्च विविधैः पण्डितैः बहुधा उक्तं वर्तते। किन्तु व्याकरणशास्त्रानुसारं वाक्यस्य स्वरूपं कथं भवति इति अस्मान् उद्दिश्य अस्मान् बोधयन्तु इति शिवराम भट्ट महाशयं यदा वयं प्रार्थितवन्तः तदा सः अङ्गीकृत्य इदानीम् अत्र आगतः। पुनः एकवारं सुहृदं स्वागतं व्याहृत्य पुनः अस्मान् उद्बोधयितुं प्रार्थये। शिवराम भट्ट आगच्छतु, अस्मान् उद्बोधयतु। धन्योऽस्मि आचार्याः। प्रथमं तावत् तत् मनसा प्रणामान् निवेदयामि। मम तत्र पीपीटी अपि वर्तते, यदि अनुमतिः दीयते तदपि कर्तुं शक्नोति। वाक्यरूपेण दर्शयितुम् इच्छामि। सन्तोष, किञ्चित् अनुमतिः तत्र दातव्या भवेत्। कृतवान् कृतं वा? न होस्ट डिसेबल्ड पार्टिसिपेंट स्क्रीन शेयरिंग इति अस्ति। एकवारं डायरेक्टर को होस्ट इदानीं प्राप्तं? सर। इदानीं दृश्यते खलु आचार्य? दृश्यते। सर्वेभ्यो नमः। विद्वन्नदीव्रात सहस्रपूर्णं तथा सहस्रप्रभुरत्नपूर्णं वेदादिवाक्यार्थतरङ्गलोलं सभासमुद्रं प्रणमामि मूर्धना। नमः सभायै साध्यक्षायै। व्याकरणशास्त्रानुसारं वाक्यविचारः इति विषयम् उपलक्ष्य किञ्चित् यदधीतं तदुद्बोधयितुं कश्चन अवसरः प्रदत्तः आयोजकैः, आचार्यैः, नीलकण्ठमहोदयैः एवं संतोष जोशी महोदयैः। अतः प्रथमं तावत् तेभ्यः धन्यवादान् उक्त्वा अत्र वाक्यम् इति शब्दश्रवणेन भिन्न शास्त्रकाराणां मतानुसारं वाक्यस्य स्वरूपं, वाक्यस्य लक्षणं तत्र भिन्न रीत्या चिन्त्यते। परन्तु व्याकरणशास्त्रानुसारं वाक्यस्य किं स्वरूपं,
वाक्यस्य किं लक्षणं, वाक्यशब्दस्य कः अर्थः, वाक्यार्थः कः भवति, एवं तत्र नैके विचाराः व्याकरणशास्त्रे प्रस्तुताः। प्रकृते केवलं वाक्यविषयम् उद्दिश्यैव ईषद् मया प्रतिपिपादयिष्यते। यद्यपि अयं महान् विषयः, यतोहि एतदर्थमेव तत्र भर्तृहरिणा वाक्यकाण्डमेव रचितमस्ति। अतः तावान् विचारः तत्र व्याकरणशास्त्रे वर्तते, परन्तु साररूपेण किञ्चित् वाक्यविचारं प्रतुष्टुषामि। वाक्यम् इति यदा एतत् शब्दं शृणुमः तदा वयं सर्वेपि जानीमः यत्र अस्माकम् आकाङ्क्षा पूर्तिर्भवति, यत्र जिज्ञासा शान्तिर्भवति, जिज्ञासा पूर्तिर्भवति, तद्वाक्यमिति वयं किमपि शास्त्रम् अपठित्वापि सामान्यतः चिन्तयितुं शक्नुमः। परन्तु मूलतः वाक्यस्य स्वरूपं कथं भवति, कथम् आगच्छति इति यदि जिज्ञासामहे तर्हि वाक्यविचारः अवश्यं तत्र ज्ञातव्यो भवति। प्रथमं तावत् वयं तत्र अवलोकयामः, वाक्यशब्दः वर्तते, वाच्यशब्दोऽपि वर्तते। अनयोः कः भेदः? एतत् त्वया वाच्यं, वाच्यार्थः इति वदामः, वाक्यार्थः इति वदामः, वाच्यं वाक्यम्, एवं वच् धातोः एव शब्दद्वयं वयं प्रयुञ्ज्महे। अनयोः तत्र किं वैलक्षण्यम् इति चेत् यदि व्याकरणशास्त्रानुसारं वयं पश्यामः वाक्यशब्दनिर्वचनविषये, तर्हि वाक्यमिति शब्दस्य, शब्दस्वरूपस्य काचित् संज्ञा भवति। तत्र एकतिं वाक्यमिति समर्थसूत्रभाष्ये कौमुद्याञ्च वयम् अवलोकयामः। वच परिभाषणे इत्यर्थकात् धातोः ऋहलोर्ण्यत् इति सूत्रेण ण्यत् प्रत्यये प्रक्रियायां चजो पुघिण्यतोः इति सूत्रेण चकारस्य कुत्वे ककारे वाक्यमिति शब्दः निष्पद्यते विभक्तिकार्ये। तत्र को विशेषः इति चेत् वचो शब्दसंज्ञायाम् इति एकं सूत्रं वर्तते। अशब्दसंज्ञायां कुत्वं न भवति इति। अतः वाच्यम् इति तत्र शब्दः कृदन्तप्रकरणे निष्पाद्यते। वाच्यम् इत्यत्र चकारस्य कुत्वं नास्ति, वाक्यम् इत्यत्र चकारस्य कुत्वं भवति। येन अर्थभेदः, तत्र कः अर्थभेदः वाच्यम् इत्यस्य एवं वाक्यम् इत्यस्य च कः वाक्य अर्थभेदः इति चेत्, वाक्यम् इति शब्दसंज्ञा इत्युक्तं। वस्तुतः अर्थस्तावत् उभयोरपि समानः। कः अर्थः इत्युक्ते व्युत्पत्त्यर्थः समानः, नाम वक्तुं योग्यम् इत्येव। नाम उच्यते इति वाक्यम्, उच्यते इति वाच्यं। वच् धातोः कर्मण्यर्थे ण्यत् प्रत्ययः उक्तः ऋहलोर्ण्यत् इति सूत्रेण। एवम् अर्हे कृत्यतृचश्च इति अर्हार्थे योग्यार्थे तत्र कृत्यप्रत्ययाः भवन्ति इति उक्तत्वात् तत्र उच्यते इति वाक्यम्, उच्यते इति वाच्यम्। एवं रूपेण व्युत्पत्त्यर्थः समानः, परन्तु तात्पर्यं नाम शब्दार्थः तत्र भिन्नो भवति। प्रकृतिप्रत्यययोजनेन शब्दार्थो भिन्नो भवति। कः अर्थः भिद्यते इत्युक्ते, वाक्यं नाम शब्दसंज्ञा, शब्दस्वरूपस्य काचित् संज्ञा। यथा वयम् इदानीं वाक्यं वदामः, नाम पङ्क्तिं वदामः, आशयं प्रकटीकुर्मः, तादृशं पङ्क्त्यादिकं तत्र शब्दसंज्ञात्वेन वाक्यत्वेन स्वीक्रियते। एवमेव वाच्यम् इत्युक्ते एतदपि वक्तुं योग्यमेव, परन्तु एतद् वस्तु भवति।
बालमनोरमायापि वाच्यं वस्तु इति एवं रूपेण तत्र अर्थः लिखितः। नाम विषयवस्तु यद् भवति तद् वाच्यं, वाच्यं विषयादिकं वस्तु विषयवस्तु इति वाच्यशब्दस्य तत्र तात्पर्यं भवति। एवञ्च वाक्यवाच्ययोः अयं भेदः अस्ति। शकन्ध्वादिषु पररूपं वाच्यम् एवं रूपेण तत्र तत्र वार्तिकेषु वाच्यं वाच्यं वक्तव्यम् उपसंख्यानम् एवं रूपेण पदानि प्रयुज्यन्ते। अतः वाच्यम् इत्यस्य वक्तव्यमिति वयं व्यवहारे अवलोकयामः। परन्तु वाक्यम् इत्यस्य एतत् त्वया वाक्यम् इति न वदामः। तत्र वाक्यम् इत्यस्य शब्दसंज्ञात्वात् एतत् संज्ञापदं भवति। यथा वर्णः पदं वाक्यम् इति शब्दस्वरूपस्य संज्ञा भवति, तद्वत् पदसमूहस्य तत्र वाक्यसंज्ञा भवति। अतः शब्दसंज्ञा इति अयं वाक्यशब्दः संज्ञावाचको भवति इति वाक्यवाच्ययोः अयं कश्चन भेदः तत्र उपवर्ण्यते। एवमेव सामान्यतः वाक्यशब्दस्य लक्षणं स्वरूपं भिन्नभिन्नशास्त्रकाराः ग्रन्थकाराः भिन्नं भिन्नं वर्णितवन्तः। यथा वैयाकरणानां सिद्धान्तस्तावत् एकतिङ्वाक्यमिति, अस्मिन् विषये पुनः अग्रेपि स्पष्टं वदिष्यामि। एकतिङ्वाक्यम् एकतिङ्विशेषकं वाक्यम् एवं रूपेण तत्र वैयाकरणानां सिद्धान्तो भवति। नाम तिङन्तेन तत्र वाक्यपूर्तिः भवति इति कारणेन एकतिङ्वाक्यम् इति वैयाकरणानां सिद्धान्तो भवति। एकतिङ् इति समर्थसूत्रभाष्ये तत्र वार्तिककारेण एकतिङ् इति उक्तं, वार्तिकमुक्तम्। अतः सिद्धान्तस्तावत् अयं वैयाकरणानां वर्तते इति। पुनः तिङ्सुबन्तचयो वाक्यं क्रिया वा कारकान्विता इति अमरकोशे वयं वाक्यस्य लक्षणं शृणुमः। तिङन्तचयः सुबन्तचयः नाम तिङन्तसुबन्तचयः वाक्यं भवति। नाम तिङन्तपदानां समूहः सुबन्तपदानां समूहः अथवा तिङन्तसुबन्तयोः चयः समूहः। नाम एकं तिङन्तम् एकं सुबन्तं न्यूनातिन्यूनं भवति चेत् तद्वाक्यं भवति इति तत्र अमरकोशे अमरसिंहेन उक्तम्। एवं पदसमूहो वाक्यमर्थसमाप्तौ इति न्यायभाष्यकाराः अपि वाक्यस्य लक्षणं वदन्ति। तेषां मते पदस्य व्याख्यानं भिन्नं वर्तते, शक्तं पदम् इत्यादिकं ते वदन्ति। अतः पदसमूहो वाक्यमिति तेषां तत्र लक्षणं। यतोहि अर्थपरिसमाप्तौ वाक्यस्यैव तात्पर्यमिति कृत्वा तत्र पदसमूहो वाक्यम् अर्थसमाप्तौ इति तैः उच्यते। एवमेव तत्र आलङ्कारिकैः वाक्यं स्याद् योग्यताकाङ्क्षा सत्ययुक्तः पदोच्चयः पदसमूहः। तत्र योग्यताकाङ्क्षा सत्ययुक्तः, योग्यता भवेत्, आकाङ्क्षा भवेत्, आसक्तिश्च भवेत्। तादृशः आकाङ्क्षा आसक्तियुक्तः पदसमूहः वाक्यम् इति तत्र आलङ्कारिकाः वदन्ति। एवमेव पौराणिकाः स्वर्गापवर्गसिद्ध्यर्थभाषितं यत् सुभाषितं वाक्यं मुनिवरैः शान्तैस्तद्विज्ञेयं सुभाषितम् इति स्वर्गापवर्गसिद्ध्यर्थभाषितं यद् सुभाषितं वर्तते, यद् शब्दस्वरूपं वर्तते, तदेव मुनिवरैः वाक्यमिति सुभाषितम् इति तज्ज्ञेयम् इति तत्र पौराणिकाः कथयन्ति इति तत्र वाक्यस्य लक्षणं वयं पुराणानुसारम् अवलोकयितुं शक्नुमः। इदानीं तत्र भाष्यमतमेव अङ्गीकृत्य कौमुद्यां त्वामौ द्वितीयायाः इति सूत्रव्याख्यानावसरे समानवाक्ये निघातयुष्मदस्मदादेशा वक्तव्याः इति वार्तिकानन्तरम् एकतिङ्वाक्यम् इति उक्तम्। तत्र एकतिङ्वाक्यम् इत्यस्य एकः तिङ् यस्य तत् अथवा एकः तिङ् यस्मिन् तत् वाक्यं भवति एकतिङ् इति। तदेव एकतिङ्विशेषकं वाक्यमित्यपि व्याख्यातं तत्र उदाहरणेषु दोषवारणाय। उदाहरणार्थं बालः पठति, बालः इति नामपदं, पठति इति क्रियापदं। तत्र एकतिङ् नाम एकं तिङन्तं वर्तते पठति इति। अतः एतद् वाक्यं यत्र एकतिङि
नाम एकस्मिन् तिङि अर्थपरिसमाप्तिर्भवति तादृशम् एकतिङ् वाक्यमिति। पुनः विशेष्यकम् इति किमर्थम् उक्तम् इत्युक्ते पचति भवति इत्यत्र एकः तिङ् नास्ति खलु इति चेत् तत्र अत एव एकतिङ् विशेष्यकम् इति उक्तम्। यतोहि पचति भवति इति क्रियापदद्वयम् अस्ति चेदपि अत्र पाको भवति इत्यर्थे पचति भवति इत्यस्य प्रयोगः क्रियते वैयाकरणैः। एवमेव पश्यमृगो धावति इत्यत्रापि पश्यति धावति इति एकस्मिन्नेव वाक्ये क्रियापदद्वयं प्रयुज्यते। अतः एकतिङ् इत्यस्य कथं तत्र सङ्गतिः इति चेत् एकतिङ् विशेष्यकम् इति वाक्यलक्षणेन यत्र एकः तिङ् विशेष्यत्वेन भवति तत्र तद्वाक्यं भवति इति कथनेन पश्यमृगो धावति इत्यत्र मृगस्य धावनं पश्य इति एकवाक्यता तत्र भूषणसारादिषु प्रतिपादिता। अत्रापि क्रियापदद्वयमस्ति चेदपि एकवाक्यमेव एकतिङ् विशेष्यकमेव वाक्यं भवति इति कृत्वा एवं रूपेण तत्र उदाहरणत्रयं दर्शयितुम् अस्माभिः शक्यते। अतः कौमुद्यनुसारं यदि एकतिङ् वाक्यम् अथवा भाष्यानुसारम् एकतिङ् वाक्यम् इति वाक्यस्य लक्षणं यदा अवलोकयामः तदा एवं रूपेण तत्र उदाहरणत्रयं दर्शयितुं शक्यते। तत्र एकतिङ् विशेष्यकम् इति पदेन अन्यानि सर्वाणि नाम सुबन्तानि एवं पचति धावति एवं रूपेण विशेषणानि क्रियापदानि वा भवन्तु नामपदानि वा भवन्तु तानि सर्वाण्यपि तत्र विशेषणत्वेन भवन्ति। एकतिङ् विशेष्यकं नाम एकमेव तिङन्तं तत्र विशेष्यं भवति इति कृत्वा अन्यानि सर्वाण्यपि विशेषणत्वेन भवति इति कृत्वा एकतिङ् विशेष्यकं वाक्यम् इत्यस्य तत्र सिद्धान्तत्वेन वैयाकरणैः प्रतिपाद्यते। एवमेव वाक्यपदीये तत्र इदानीमेव उक्तं सम्पूर्णं वाक्यकाण्डमेव द्वितीयं काण्डं यद्वर्तते वाक्यकाण्डमिति तत्र वाक्यविचारः एव भर्तृहरिणा वाक्यपदीये विस्तृततया प्रतिपादितः। तत्र प्रथमकारिकाद्वयमस्ति आख्यातशब्दसङ्घातो जातिसङ्घातवर्तिनी एको नवयवः शब्दः क्रमोबुद्ध्यनुसंहृतिः पदमाद्यं पृथक् सर्वं पदं साकाङ्क्षमित्यपि वाक्यं प्रतिमतिर्भिन्ना बहुधा न्यायवादिनाम् इति। नाम आख्यातशब्दः वाक्यं, सङ्घातः वाक्यं, सङ्घातवर्तिनी जातिः वाक्यं, एकोनवयवः एकः अनवयवः शब्दः वाक्यं, क्रमः शब्दः वाक्यं, बुद्ध्यनुसंहृतिः वाक्यं, आद्यं पदं वाक्यं, पृथक् सर्वं पदं साकाङ्क्षं वाक्यम् इति तत्र वाक्यपदीये भर्तृहरिणा अष्टौ वाक्यलक्षणानि वाक्यस्वरूपं तत्र उक्तं लक्षणानि उक्तानि। तदेव वाक्यं प्रति मतिर्भिन्ना बहुधा न्यायवादिना नाम न्यायवादिनाम् इत्युक्ते विदुषां बहुधा वाक्यं प्रति मतिर्भिन्ना वर्तते। नाम वाक्यमुद्दिश्य विदुषां तत्र विचाराः अभिप्रायाः भिन्नाः भिन्नाः सन्ति इति तत्र आदावेव वाक्यकाण्डे भर्तृहरिणा प्रतिपादितं। तत्र क्रमशः अवलोकयामः। यथा आख्यातशब्दः इदानीमेव अस्मिन् विषये मया उक्तमस्ति। ततः अष्टौ वाक्यलक्षणानि तत्र प्रतिपादितानि। प्रथमं तावत् आख्यातशब्दः वाक्यम् इति वर्तते। नाम आख्यातशब्दः इत्युक्ते केवलं तिङन्तम्, एकं तिङन्तं प्रयुज्यते तद्वाक्यं भवति। यथा आख्यातशब्दे नियतं साधनं यत्र गम्यते तदप्येकं समाप्तार्थं वाक्यमित्यभिधीयते इति तत्र लिखितं। नाम आख्यातशब्दे वाक्ये यत्र यस्मिन् वाक्ये नियतं निश्चयरूपेण कारकं साधनम् इत्युक्ते कारकं गम्यते तदपि एकमित्युक्ते केवलम् आख्यातं, समाप्तार्थम् इत्युक्ते आकाङ्क्षा परिपूर्णार्थं वाक्यमित्यभिधीयते। इदानीं पठति लिखति इति एतदपि एकं वाक्यं भवति। आख्यातशब्दः अपि तत्र वाक्यं भवति। सुबन्तचयः तिङन्तचयः एव भवेदिति तत्र नास्ति आग्रहः। यतोहि तत्र पिधेहि
इति तत्र उच्यते वाक्यपदे पिधेहि पिधेहि इति वाक्यश्रवणेन किं जायते द्वारं पिधेहि इति जायते तत्र अवश्यं कारकादीनाम् अध्याहारः अथवा पदप्रयोगे क्रियापदस्य अध्याहारो वा तत्र अवश्यं भवति अतः एकस्य पदस्य प्रयोगे अन्येषां पदानां तत्र प्रयोगः नास्ति अपेक्षा नास्ति इति अस्य नार्थः परन्तु लिखति पठति इति पदेनापि तत्र आकाङ्क्षापूर्तिर्भवति नाम वाक्यं भवति तत्र द्वारम् इत्यादिकं तत्र अध्याह्रियते चेदपि वाक्यं तु भवति पठति इति क्रियापदेन वाक्यं तु भवति इति तत्र उच्यते आख्यातशब्दे नियतं यतोहि निश्चयरूपेण तत्र अवश्यं कारकं भवत्येव यतोहि क्रिया वर्तते चेत् तत्र कर्ता अवश्यं भवेत् कारकम् अवश्यं भवेदेव परन्तु पठति इत्यनेनापि तत्र क्रियां करोति इति ज्ञायते कः इति अथवा किम् इति विशेषजिज्ञासायां तत्तत् पदानि प्रयुज्यन्ते आकाङ्क्षाः भवन्ति अतः पठति इति आख्यातशब्दः अपि वाक्यं भवति इति तत्र केषाञ्चन मतमस्ति एवमेव सङ्घातो वाक्यम् इति द्वितीयं लक्षणमस्ति वाक्यस्य सङ्घातः इत्युक्ते कस्य सङ्घातः पदानामेव पदानां सङ्घातः पदसङ्घातो वाक्यम् इति अस्य तात्पर्यं यथा इदानीम् अस्माभिः ज्ञायते एव व्यवहारे रामो गच्छति इति तत्र पदानां समूहः वर्तते पदानां समूहः इत्युक्ते तत्र क्रियापद समूहः नामपदसमूहः एवं सर्वमपि स्वीक्रियते पदसङ्घातः इत्यनेन सुप्तिङन्तं पदम् अतः रामः गच्छति इत्यादिकम् उक्तं सन्दर्भानुसारं पचति भवति इति क्रियापदसमूहः अपि भवति एवं त्वया शयितव्यम् इति नामपदसमूहः अपि भवितुमर्हति तदपि वाक्यमेव अतः क्रिया भवति त्वया शयितव्यम् इत्यादिषु रामः गच्छति इत्यादिषु तत्र क्रियापदं भवति क्रिया भवति इत्येव अतः एवञ्च क्रिया तु सर्वत्र भवत्येव परन्तु क्वचित् क्रियायाः प्रयोगः क्रियते क्वचित् न क्रियते तत्र अध्याहारेण आकाङ्क्षापूर्तिर्भवति इति तत्र अपरः विषयः एवञ्च अत्र पदसमूहः वाक्यम् इति यथा रामः गच्छति इत्यादिषु तत्र गुणभावेन साकाङ्क्षं तत्र नाम प्रवर्तते साध्यत्वेन निमित्तानि क्रियापदमपेक्षते इति तत्र वाक्यपदे एव उक्तमस्ति गुणभावेन साकाङ्क्षम् इत्युक्ते यत्र नामपदं गुणभावेन साकाङ्क्षम् इत्युक्ते विशेषणभूतं गुणभावेन इत्युक्ते विशेषणभूतं साकाङ्क्षम् इत्युक्ते आकाङ्क्षा सहितं तत्र आकाङ्क्षा अवश्यं प्रवर्तते एव नाम उदाहरणार्थं रामः इति वदामः तर्हि गच्छति इति तत्र अवश्यम् आकाङ्क्षा भवति नामपदप्रयोगे क्रियापदस्य आकाङ्क्षा भवति गच्छति इति क्रियापदस्य प्रयोगे रामः इति नामपदस्य आकाङ्क्षा भवति अतः एतत् पदसमूहः वाक्यम् इति तत्र तात्पर्यम् उच्यते एवमेव तृतीयं लक्षणं भवति सङ्घातवर्तिनी जातिः वाक्यम् इति तृतीयं लक्षणं सङ्घातवर्तिनी जातिः सङ्घाते वर्तते जातिः पदसङ्घाते जातिर्वर्तते नाम पदसमूहे वाक्ये पदसमूहः एव वाक्यं तत्र जातिः इत्यर्थः इदानीं व्यक्तिः अत्र न स्वीक्रियते व्यक्तीनाम् आनन्त्यात् जातिः स्वीक्रियते अतः सङ्घातवर्तिनी जातिः वाक्यम् इति अस्मिन् लक्षणे उच्यते हे देवदत्तगामभ्याजदण्डेन इति तत्र किमर्थं तत्र जातिः स्वीक्रियते सङ्घातवर्तिनी जातिः वाक्यम् इति वाक्यस्य लक्षणम् उच्यते इत्युक्ते यदा वयं पदसमूहः वाक्यम् इति वदामः तदा तु तत्र सखण्डवाक्यं भवति जातिः वाक्यम् इति वदामः तर्हि अखण्डवाक्यं भवति कथमिति चेत् इदानीं
रामः ग्रामं गच्छति इति वाक्यं यदि प्रयुञ्ज्महे तर्हि तदेव वाक्यम् अन्यः प्रयुङ्क्ते तर्हि तस्य तद्वाचकत्वं भिन्नं भवति। नाम प्रत्युच्चारणं प्रतिपुरुषं प्रतिक्षणं च तत्र पदसङ्घातः भिद्यते, अतः वाचकत्वमपि भिन्नं स्यात्। तदर्थं अनन्तापु जातिः स्वीक्रियते, पदसङ्घातवर्तिनी जातिः। तर्हि जातेः एकत्वात् व्यक्तिपक्षे नाम पदसमूहो वाक्यमिति पक्षे व्यक्तीनाम् आनन्त्यात् प्रतिपुरुषं प्रत्युच्चारणं प्रतिक्षणं च तत्र उच्चारणं नाम वाचकत्वं भिन्नं भिन्नं भवति इति कारणेन लाघवं भवति। अतः लाघवात् पदसङ्घातगता या जातिर्वर्तते सा एका भवति इति कारणेन एकस्याः जातेः तत्र पदसङ्घातवर्तिन्याः वाक्यत्वम् उच्यते। उदाहरणार्थं रामः ग्रामं गच्छति इति वर्तते, अत्र पदसमूहः वर्तते, ज्ञायते एव। अत्र पदसङ्घाते या एकत्वजातिः या जातिर्वर्तते तां जातिं स्वीकुर्मश्चेत् तर्हि प्रतिपुरुषं प्रतिक्षणं प्रत्युच्चारणं भिन्नं भवति चेदपि तद्गता जातिरेका इति कृत्वा शक्तीनाम् आनन्त्यं न भवति इति तत्र व्यभिचारदोषः कश्चित् अस्मिन् पक्षे निवारितः। अतः केषाञ्चन मतम् एतदस्ति सङ्घातवर्तिनी जातिः वाक्यम् इति। तत्र व्यक्तिपक्षे आनन्त्यात् लाघवं भवति जातिपक्षे इति कृत्वा तैः एतद् लक्षणं प्रतिपाद्यते। एवमेव चतुर्थं लक्षणं भवति एकोनवयवशब्दः वाक्यम्। एकः शब्दः सः अवयवरहितः सः एव वाक्यम् इति। नाम वस्तुतः वयं व्यवहारे वदामः तत्र वर्णः पदं वाक्यम् एवं रूपेण क्रमेण तत्र प्रतिपादयामः। एषा अपोद्धारकल्पना इत्युक्ते एषा भेदकल्पना यद्यपि व्यवहारे वर्तते, परन्तु अस्मिन् पक्षे अस्मिन् मते एतादृशभेदः नास्ति। नाम वर्णः वर्णसमूहः पदं पदसमूहः वाक्यम् एवं रूपेण तत्र क्रमेण एवं भेदः नोच्यते अस्मिन् पक्षे। अवयवरहितः एव साक्षात् तत्र वाक्यम्। इदानीं रामः ग्रामं गच्छति इति यदि आशयः प्रतिपादनीयः तर्हि साक्षात् सः तद्वाक्यमेव प्रयुज्यते। तत्र रामः इति पदं ग्रामम् इति पदं गच्छति इति पदम् एवं रूपेण पृथक्तया पदसमूहत्वेन अवयवशः तत्र अर्थः नोच्यते। अतः तत्र साक्षात् अवयवरहितः रामः ग्रामं गच्छति इति समुदायः एव तत्र वाक्यं भवति। अतः रामः इति पृथक् पदं ग्रामम् इति पृथक् पदं गच्छति इति पृथक् पदम् इति अस्मिन् पक्षे भेदः नास्ति। अतः अवयवरहितः वाक्यस्फोटः एकः एव तत्र शब्दः वाक्यम् इति एकोनवयवशब्दः वाक्यम् इति अस्य लक्षणस्य वाक्यलक्षणस्य आशयो भवति। अन्यथा रामः इति रामः ग्रामं गच्छति इति वाक्यस्य अवयवो भवति इति स्वीकरणीयं भवेत्। अतः अत्र रामः ग्रामं गच्छति इति वाक्ये रामः इत्यस्य पृथक् पदत्वं नास्ति, ग्रामम् इति पदस्यापि पृथक् अस्तित्वं नास्ति, गच्छति इत्यस्यापि पृथक् अस्तित्वं नास्ति। यः आशयः अस्माभिः प्रतिपादयितुम् इष्यते सः आशयः एव सम्पूर्णवाक्येन प्रतिपाद्यते। अतः तत्र कोऽपि अवयवः नास्ति, वर्णपदवाक्यरूपेण अवयवः नास्ति, साक्षात् अर्थसमाप्तिबोधकः शब्दः एव तत्र वाक्यं भवति। अवयवरहितः एव तत्र वाक्यस्फोटात्मकः शब्दः वाक्यं भवति इति अस्य तात्पर्यमस्ति। एवमेव क्रमः वाक्यम्।
क्रमः इति पदक्रमः, पदानां क्रमः। तत्र तिङन्तानां भवितुमर्हति, सुबन्तानां भवितुमर्हति। पदानां क्रमः इत्युक्ते पौर्वापर्यं, पूर्वापरीभूतानि पदानि नाम तत्र परस्परं सम्बद्धानि भवेयुः। तानि पदान्येव वाक्यम् इति तत्र केषाञ्चन मतं। सन्त एव विशेषाये पदार्थेषु व्यवस्थिताः ते क्रमादनुगम्यन्ते न वाक्यमभिधायकम् इति तत्र पदसमूहः एव वाक्यं, पदक्रमः एव वाक्यं, तत्र पृथक्तया वाक्यम् अभिधायकं न भवति। नाम इदानीं पदानाम् अपेक्षया पदेभ्यः पृथक् वाक्यम् इति तत्र वाक्यस्य लक्षणं नास्ति। पदक्रमः एव वाक्यं। नाम पौर्वापर्यम्, इदानीं रामः ग्रामं गच्छति अथवा ग्रामं रामः गच्छति इति वा भवतु, तत्र पौर्वापर्ये चिन्ता नास्ति, परन्तु परस्परम् असम्बद्धानि पदानि न भवेयुः। अत एव तत्र पौर्वापर्यं पूर्वापरीभूतानि पदानि इति तत्र लक्षणे उच्यते। अतः पदानां क्रमः इत्युक्ते तत्र क्रियायां यानि पदानि अन्वितानि भवन्ति तादृशपदानां समूहः, तत्र क्रियापदमपि पदत्वेनैव अन्तर्भवति। अतः एतेषां क्रमेण अनुगमः एव वाक्यं, तदेव वाक्यं, स एव पदसमूहः। अतः पदसमूहः वाक्यम् इत्यस्य तत्र वाक्यम् इति पदसमूहात् अतिरिक्तं किमपि नास्ति। अत एव न वाक्यमभिधायकम् इति उच्यते। अभिधायकं किञ्चित् वाक्यमिति तत्र पदसमूहातिरिक्तं न भवति इति अस्य लक्षणस्य आशयो भवति। तत्र उदाहरणानि तावत् प्रायः सर्वत्र समानानि भवन्ति, परन्तु लक्षणं तत्र भिन्नं भिन्नं भवति। तेषां भिन्नभिन्नलक्षणानां दृष्टिः भिन्ना इति कृत्वा एवं तत्र अष्टविधलक्षणानि वाक्यपदीये प्रतिपादितानि। एवमेव तत्र षष्ठं लक्षणं भवति बुद्ध्यनुसंहृतिः वाक्यम्। बुद्ध्या उपसंहृतिः वाक्यम् इति। नाम तत्र वस्तुतः पदबुद्धिः वर्तते। इदानीम् एकं वाक्यं वदामश्चेत् तत्र भिन्नभिन्नपदानि अस्माभिः कल्प्यन्ते। अतः एतत् सर्वमपि तत्र बुद्ध्या कल्पितमस्ति। बुद्ध्या प्रकल्प्य अस्माभिः वाक्यत्वेन नाम पदसमुदायरूपत्वमेव अस्माभिः बुद्ध्या प्रकल्प्य वाक्यम् इति व्यवह्रियते। एतद् वाक्यम् इति व्यवह्रियते। वस्तुतः तत्र भेदः नास्ति, यतोहि एतद् अखण्ड वाक्यजातिस्फोटे इदं लक्षणं भवति, बुद्ध्या उपसंहृतिः। अतः बुद्ध्यनुसंहृतिः वाक्यम् इति। यदन्तःशब्दतत्त्वं तु नादैरेकं प्रकाशितं तदाहुरपरे शब्दं तस्य वाक्ये तदेकता इति तत्र वाक्यपदे उच्यते। अतः वस्तुतः रामः ग्रामं गच्छति एवं रूपेण भिन्नभिन्नपदानां बुद्धिः अस्मासु वर्तते। तथापि तत्र अस्माभिः तानि पदानि संयोज्य मेलयित्वा बुद्ध्या एकत्वं प्रतिपाद्यते। यथा अनेके घटाः भवन्ति, तत्र कृष्णघटः, पीतघटः, नीलघटः एवं रूपेण भिन्नभिन्नवर्णीयाः घटाः भवन्ति, अतः घटाः इति वदामः। परन्तु तत्र घटत्वम् इति यथा अस्माभिः बुद्ध्या जात्या यथा एकत्वं तत्र प्रतिपाद्यते, तद्वत् बुद्ध्या एव अस्माभिः एकत्वं प्रतिपाद्यते। अत्र जातिः इति न स्वीक्रियते, जातेः लक्षणं तु पूर्वमुक्तं, पदसङ्घातवर्तिनी जातिः वाक्यम् इति पूर्वमुक्तम्। अत्र तु बुद्ध्यनुसंहृतिः वाक्यम् इत्यस्य अयमाशयः। तत्र वस्तुतः भिन्नभिन्नबुद्धिः वर्तते। रामबुद्धिः, ग्रामबुद्धिः, गच्छति इति क्रियापदबुद्धिः, एवं रूपेण वस्तुतः तत्र भिन्नभिन्नबुद्धिर्वर्तते। तथापि एतेषाम् उपसंहारः नाम एकत्वेन यदा प्रतिपाद्यते तदा एव तत्र उपसंहारः, उपसंहृतिः, बुद्ध्या उपसंहृतिः इति उच्यते। तद् एकं वाक्यं भवति इति। तत्र भिन्नभिन्नपदबुद्धीनां कल्पितानाम् अनुक्रमेण तत्र उपसंहारः एव वाक्यं भवति इति अस्य वाक्यलक्षणस्य आशयो भवति।
एवमेव सप्तमं लक्षणं भवति पदमाद्यं वाक्यम्, आद्यं पदं वाक्यम् इति। तत्र यदा वाक्यम् अस्माभिः प्रयुज्यते तदा पदानाम् आरम्भः क्रियते। तत्र सुबन्तानां वा तिङन्तानां वा पदानाम् आरम्भः क्रियते। अतः अनेकपदारब्धं सखण्डं वाक्यम् इति अस्मिन् मते उच्यते। यथा इदानीम् उदाहरणार्थं साक्षात् क्रियते इति वर्तते। साक्षात् क्रियते, तत्र साक्षात् पदमेव साक्षात् क्रियते इति वाक्यार्थस्य बोधकं भवति। तद् वाक्यं भवति। साक्षात् इत्यनेन साक्षात् क्रियते इति आशयः बोध्यते। तर्हि साक्षात् इत्यनेनैव बोध्यतां क्रियते इति पदस्य कुतः प्रयोगः इति चेत् तत्र साक्षात्कारार्थे साक्षादिति पदं साक्षात्कारार्थं बोधयति इति आद्यपदं वाक्यम् इति उक्तम्। क्रियते इति पदस्य किमर्थम् इत्युक्ते साक्षात्कारार्थे शक्तिं तत्र द्योतयितुं, नाम साक्षात् इत्यस्य साक्षात्कारार्थे प्रयोगो वर्तते इति द्योतयितुं तत्र क्रियते इति क्रियापदस्य प्रयोगः इति पूर्वपदस्य, नाम तदर्थे शक्तिद्योतकं भवति। पूर्वपदस्य इत्युक्ते साक्षात् इति पदस्य तदर्थे इत्युक्ते साक्षादर्थे साक्षात्कारार्थे अर्थं बोधयितुं एतत् पदम् आवश्यकं भवति। अतः क्रियते इति शब्दस्यापि प्रयोगः क्रियते। अन्यथा आद्यपदेनैव यदि आशयः अवगम्येत तर्हि उत्तरपदस्य कुतः वा प्रयोगः इति संशयः अस्मासु स्यात्। अतः तदर्थमेव शक्तिद्योतनार्थमेव तत्र क्रियते इति पदस्य प्रयोगः क्रियते। अन्यथा साक्षात् पदेनैव आद्यं पदं वाक्यं खलु, अतः प्रथमपदेनैव वाक्ये गम्यमाने द्वितीयपदस्य प्रयोगः अप्रयुक्तः स्यात्। परन्तु तस्यापि प्रयोगः क्रियते, यतोहि तत्र समुदायार्थे एतस्य शब्दस्य प्रयोगः, नाम साक्षात्कारार्थे साक्षात् शब्दस्य प्रयोगः इति कदा ज्ञायते इत्युक्ते यदा क्रियते इति शब्दस्य प्रयोगः क्रियते। अतः तत्र आद्यं पदं साक्षात्कारार्थबोधकं भवति, तदर्थं क्रियते इत्यस्यापि प्रयोगः क्रियते इति आद्यं पदं वाक्यम् इत्यस्य तत्र आशयो भवति। एवमेव तत्र अन्तिमं लक्षणं भवति, अष्टमं लक्षणं पृथक् सर्वं पदं साकाङ्क्षं वाक्यं। नाम पदानि पृथक् पृथक् वर्तन्ते। रामः इति पृथक् पदं, ग्रामः इति पृथक् पदं, गच्छति इति पृथक् पदं। परन्तु पृथक् पृथक् पदं चेदपि तत्र साकाङ्क्षं परस्परं सम्बद्धं वर्तते। पदान्तरसम्बद्धं, पदान्तरसाकाङ्क्षं वर्तते। नाम तत्र आद्यं पदं भवतु, मध्यमं पदं भवतु, अन्तिमं पदं वा भवतु, तत्र एतत् परस्परसम्बद्धं समुदितं तत्र वाक्यं भवति। वस्तुतः भिन्नमेव, पृथक् पृथक् पदं वर्तते, आकाङ्क्षा सहितमस्ति, परस्परं सम्बद्धं वर्तते। अतः एतत् समुदितं, तत्र आद्यं मध्यम् अन्त्यं वा यत् पदमस्ति तत् समुदितं वाक्यं भवति इति अस्य आशयः। यथा कविता ग्रन्थं पठति इति उदाहरणार्थम् अस्ति चेत् कविता इति पृथक् पदं स्वीक्रियते, ग्रन्थमिति पृथक् पदत्वेन स्वीक्रियते, पठति इति पृथक् पदत्वेन स्वीक्रियते। परन्तु परस्परं तत्र आकाङ्क्षा सहितमस्ति, परस्परं सम्बन्धः अस्ति। कविता एव तत्र ग्रन्थं पठति, ग्रन्थं का पठति इत्युक्ते कविता एव पठति। एवं रूपेण परस्परं तत्र एकवाक्यता वर्तते, परस्परं सम्बन्धः वर्तते। अतः परन्तु एतानि पृथक् वर्तन्ते, तत्र एकत्वं नास्ति। इत्युक्ते पदानाम् एकत्वं नास्ति, परन्तु आकाङ्क्षा वर्तते, परन्तु एकवाक्यता अपि वर्तते। अतः एतत् प्रत्येकं लक्षणमपि तत्र ईषद् भिन्नं भिन्नं वर्तते इति प्रतिपादयितुं तत्र पृथक् सर्वं पदं साकाङ्क्षं वाक्यम् इति अन्तिमं लक्षणं तत्र उक्तमस्ति। एवञ्च एतानि अष्टौ लक्षणानि यदा अवलोकयामः तदा एवं ज्ञायते, तत्र यद् लक्षणत्रयमस्ति, सङ्घातवर्तिनी जातिः वाक्यम्, एकोनवयवः शब्दः वाक्यं, बुद्ध्यनुसंहृतिः वाक्यम् इति यद् लक्षणत्रयमस्ति, एतत् वैयाकरणानाम् अखण्डवाक्यस्फोटपक्षे
एतत् युज्यते अथवा पक्षम् अखण्डवाक्यस्फोटपक्षं प्रतिपादयन्ति एतानि त्रीणि लक्षणानि। अतः एतदपि अस्माभिः वक्तुं शक्यते। एवमेव अन्यानि पञ्च लक्षणानि सन्ति। त्रीणि लक्षणानि तु वाक्यपदीयानि प्रयुक्तानि अखण्डवाक्यस्फोटः अयं वैयाकरणानां सिद्धान्तः। इत्युक्ते तत्र कोऽपि भेदः नास्ति, वर्णपदवाक्यरूपेण भेदः नास्ति, वाक्यमेव अखण्डं वाक्यं, तत्र भेदः कर्तुं न शक्यते इति सिद्धान्ते। एतत् सर्वमपि उपायाः शिक्षमाणानां बालानाम् उपलालनाः असत्ये वर्त्मनि स्थित्वा ततः सत्यं समीहते इति यदुक्तं तदाधारीकृत्य एतत् सर्वं तत्र वर्णः पदं वाक्यम् इति भेदः। वस्तुतः वैयाकरणानां मते कोऽपि भेदः नास्ति, वर्णपदवाक्यरूपेण वाक्यमेव अखण्डं वाक्यमेव तत्र सिद्धान्तत्वेन प्रतिपाद्यते इति अखण्डवाक्यस्फोटं पोषयन्ति एतानि त्रीणि वाक्यलक्षणानि। एवमेव अग्रे यानि पञ्चलक्षणानि वर्तन्ते, आख्यातशब्दः वाक्यं, पदसङ्घातः वाक्यं, पदक्रमः वाक्यम्, आद्यं पदं वाक्यं, पृथक् सर्वं पदं साकाङ्क्षं वाक्यम्। अत्र पदानां पृथक् पृथक् प्रयोगः कृतः, अतः अत्र सखण्डवाक्यस्फोटः इति पक्षस्य पोषकाणि एतानि लक्षणानि भवन्ति। यतोहि आख्यातशब्दः वाक्यम् इति उक्तं, तत्र पुनः सुबन्तपदानि भवन्ति, अतः पृथक् पदत्वम् इति ज्ञायते। सङ्घातः पदम् इति वर्तते, तर्हि पदसमूहः इति कारणेन प्रत्येकं पदमस्ति इति ज्ञायते। पदक्रमः इत्यनेनापि भिन्नपदानि सन्ति इति ज्ञायते। आद्यं पदम् इत्यनेनापि अन्यानि पदानि सन्ति इति ज्ञायते। पृथक् सर्वं पदम् इत्यनेन इति लक्षणेनापि पदं पृथक् पृथक् वर्तते इति ज्ञायते। अतः अत्र वाक्यस्य सखण्डत्वं, तत्र भेदत्वं प्रतिपाद्यते, नाम पदं भिन्नं वाक्यं भिन्नम् इति। एकवाक्यता तु सम्पाद्यते, परन्तु पदम् इत्यस्य स्वरूपं भिन्नं, वाक्यम् इत्यस्य स्वरूपं भिन्नम् इति अत्र सखण्डवाक्यस्फोटः एतैः पञ्चभिर्लक्षणैः तत्र प्रतिपाद्यते। एवमेव तदेव इदानीम् उक्तं, तत्र वाक्यपदे एव ब्रह्मकाण्डे उच्यते, पदेन वर्णा विद्यन्ते वर्णेष्ववयवा न च वाक्यात् पदानामत्यन्तं प्रविवेको न कश्चन प्रविभागो न कश्चन इति उच्यते। नाम वस्तुतः यदि विचारयामः, अवलोकयामः, तर्हि पदे न वर्णाः विद्यन्ते, पदे वर्णाः न सन्ति, वर्णेषु पुनः अवयवाः अपि न सन्ति। एवं वाक्यात् वाक्यापेक्षया पदानाम् अत्यन्तं प्रविभागः न कश्चन विद्यते, प्रविवेकः न कश्चन विद्यते। अतः तत्र अखण्ड वाक्यस्फोटः अनेकव्यक्त्यभिव्यङ्ग्या जातिस्फोट इति स्मृता इति तत्र वाक्यपदे एव उच्यते। अतः वस्तुतः परमार्थतः कोऽपि भेदः नास्ति, परन्तु व्यवहारसन्दर्भे एते सर्वे भेदाः स्वीक्रियन्ते इति तत्र सखण्डत्वम् अखण्डत्वम् इति वाक्यस्फोटविचारसन्दर्भे वाक्यस्य लक्षणानि प्रतिपाद्यन्ते। एवमेव तत्र वाक्यपदे एव निघातादिव्यवस्थार्थं शास्त्रे यत् परिभाषितं साकाङ्क्षावयवं तेन न सर्वं तुल्यलक्षणम् इति तत्र अयं दण्डो हरानेन इति वाक्यमस्ति। तत्र निघातादि स्वरार्थं व्यवस्थार्थं साकाङ्क्षावयवं वाक्यम् एतादृशं समानलक्षणम् अन्यत् नास्ति इति तत्र वाक्यपदे प्रतिपादितं। साकाङ्क्षावयवम् इत्युक्ते तत्र भिन्नभिन्नपदसहितं वाक्यं भवति। यथा अयं दण्डः हर अनेन इति, यद्यपि तत्र अयं दण्डो वर्तते हर अनेन इति तत्र वाक्यद्वयं यद्यपि दृश्यते, अयं दण्डः वर्तते अनेन हर इति, परन्तु एकवाक्यमेव प्रयुज्यते, अयं दण्डो हरानेन, अनेन दण्डेन हरतु इति। एवमेव ओदनं पच मम भविष्यति, मम बुभुक्षा शान्तिर्भविष्यति इति वा। अतः अत्रापि यद्यपि तत्र वाक्यद्वयं भासते, परन्तु साकाङ्क्षावयवम् इति उक्तं, नाम आकाङ्क्षा सहितं यद् भवति तदेव वाक्यं।
अतः अत्र अयं दण्डः हरानेन, अयं दण्डः दण्डेन किं कर्तव्यं, हरानेन इति तत्र आकाङ्क्षा वर्तते। अतः साकाङ्क्षावयवं वाक्यम् इति कथनेन अत्र अयं दण्डः इति एकवारं स्थगयित्वा हरानेन इति उच्यते चेदपि तत्र एकवाक्यत्वहानिः आकाङ्क्षावयव वाक्यम्। हरि ओम्, किमपि उच्यते वा? न न न न अग्रे सरतु, एवमेव भाषते स्म। किमपि प्रश्नः अस्ति वा चिन्तयतु। अस्तु, न न अग्रे एवं रूपेण यद्यपि यतोहि वाक्यस्य काचित् शैली भवति, वाक्यस्य किञ्चित् सौन्दर्यं भवति, तदा एतादृशप्रयोगाः क्रियन्ते। तत्र किञ्चित् पदम् अध्याह्रियते, कदाचित् अध्याहारेण विनापि आशयः अवगम्यते। तादृशसन्दर्भे एतादृशं लक्षणं तत्र वाक्यपदीये उक्तं। साकाङ्क्षावयवम् अनेनैव अस्य वाक्यस्य आशयः अस्माभिः ज्ञायते, अथवा लक्षणस्य आशयः अस्माभिः ज्ञायते। एवमेव तत्र अग्रे एव उच्यते स एव अर्थः तत्र मीमांसाकारैः यः उक्तः तादृशः आशयः अत्र वाक्यपदीये उच्यते, प्रतिपाद्यते। साकाङ्क्षावयवं भेदे परानाकाङ्क्षशब्दकं कर्माभिधानं गुणवदेकार्थं वाक्यमिष्यते इति तत्र उच्यते। कर्म इति दोषः अस्ति, मुद्रणदोषः। कर्म इत्युक्ते क्रिया, एकार्थं वाक्यमिष्यते। यतोहि एकस्मिन्नेव वाक्ये भिन्नभिन्नार्थाः भवन्ति चेत् पुनः आशयः परिपूर्णो न भवति। अतः तत्र आकाङ्क्षा सहितं वर्तते, परन्तु परानाकाङ्क्षशब्दकम् इत्युक्ते अन्येषां शब्दानां यथा दशदाडिमाः षडपूपाः इत्यादिकम् उच्यते, तद्वत् असम्बद्ध आकाङ्क्षारहित शब्दानां तत्र प्रयोगः नास्ति, परन्तु आकाङ्क्षा सहितमपि वर्तते। अतः आकाङ्क्षा सहितम् आकाङ्क्षारहितं। परानाकाङ्क्षा इत्युक्ते अन्येषां शब्दानां, नाम एतद्वाक्यासम्बद्धानां शब्दानाम् आकाङ्क्षा तत्र नास्ति, परन्तु एतद्वाक्यसम्बद्धानाम् आकाङ्क्षा तु भवति। अत एव गुणवद् एकार्थं वाक्यमिष्यते इति। अतः कर्मप्रधानं, तत्र कर्मप्रधानमिति भवेत्। कर्मप्रधानं, कर्म इत्युक्ते क्रिया इत्यर्थः। नाम तत्र क्रियाप्रधानमाख्यातम् इति उच्यते। अत्र कर्मप्रधानम् इत्युक्ते क्रियाप्रधानम् इत्यर्थः। तदेव वाक्यं भवति, क्रियाप्रधानमेव वाक्यं भवति। अन्यत् सर्वं गुणवत्, तदपि एकार्थं, नाम एकमेव अर्थं प्रतिपादयति एकस्मिन् समये तद्वाक्यं। तत्र आकाङ्क्षा भवति अन्येषां शब्दानाम् इत्युक्ते तस्मिन् वाक्ये येषां शब्दानाम् अपेक्षा वर्तते, आकाङ्क्षा वर्तते, तान् शब्दान् परित्यज्य अन्येषां शब्दानाम् आकाङ्क्षा न भवेत्। तदा तर्हि तत्र यथा राज्ञः पुरुषः देवदत्तस्य इति यथा तत्र शब्दाः भवन्ति, तद्वत् अन्येषां शब्दानामपि मिश्रीकरणे एकवाक्यता न भवेत्, तत्र आशयः अपि नावगम्यते। अतः अनाकाङ्क्षा आकाङ्क्षा इति द्वयोः शब्दयोः प्रयोगः तत्र वाक्यपदीये कृतः। एवमेव एतत् पूर्वमेव उक्तम्। इदानीं वाक्यपदीये 8 लक्षणानि प्रतिपादितानि। भाष्ये, समर्थसूत्रभाष्येपि तत्र वाक्यलक्षणं प्रतिपादितं। तादृशं लक्षणमेव आश्रित्य वैयाकरणैः, ग्रन्थकारैः, शास्त्रकारैः, नागेशादिभिः किं लक्षणम् उक्तम् इति चेत्, तत्र लघुशब्देन्दुशेखरे समानवाक्ये निघातयुष्मदस्मादेशाः वक्तव्याः इति वार्तिकव्याख्यानावसरे तत्र नागेशेन एवं प्रतिपादितं। कारकान्वितक्रियाबोधक सुबन्तचय तिङन्तचयानां सुबन्ततिङन्तचयानां वाक्यत्वं। नाम तत्र पदत्रयमस्ति, सुबन्तचयः, तिङन्तचयः, सुबन्ततिङन्तचयः, तद्वाक्यं भवति इति तत्र समानवाक्ये तत्र वाक्यलक्षणं नागेशेन प्रतिपादितं। सुबन्तचयः वाक्यम् इत्यस्य देवदत्तेन शयितव्यम् इति उक्तं। तत्र पुनः शयितव्यं भविष्यति, भवेत् इति
अपेक्षा नास्ति यद्यपि नाम आकांक्षा परिपूर्तिः भवति तावतापि यतोहि क्रिया वर्तते तत्र अतः देवदत्तेन शयितव्यम् इत्युक्ते शयनं करणीयम् इति तत्र क्रिया अस्ति अतः सुबन्तचयः अपि अत्र वाक्यं भवति एवमेव तिङन्तचयः यथा पचति भवति पाको भवति इत्यर्थे पचति भवति इति तिङन्तसमुदायस्यापि यथा पश्यमृगो धावति इति वर्तते तद्वत् तिङन्तचयस्यापि तिङन्तसमुदायस्यापि वाक्यत्वं वर्तते सुबन्ततिङन्तचयः इति प्रसिद्धमेव यथा उत्तमः चैत्रः उत्तमं पचति मृदु पचति एवं रूपेण सुबन्ततिङन्तचयः पुनः उत्तमः चैत्रः पचति भवति एवं रूपेण सुबन्तचयः अपि अस्ति तिङन्तचयः अपि वर्तते एवं रूपेण सुबन्तचयो वाक्यं भवति तिङन्तचयो वाक्यं भवति सुबन्ततिङन्तचयोपि वाक्यं भवति इति तत्र शेखरकारेण शेखरे प्रतिपादितमस्ति एतत् सर्वं किञ्चित् विशदतया ज्ञातुमेव वस्तुतः तत्र लक्षणं तावत् समर्थसूत्रभाष्ये यदुक्तं तद् प्रतिपाद्यते आरम्भे एतादृशलक्षणानि वाक्यविस्तारज्ञानार्थं ज्ञातव्यानि भवन्ति येन इतोपि बुद्धिविस्तारो भवति इति कारणेन अतः तत्र वार्तिकमुक्तम् आख्यातं सविशेषणं वाक्यम् इति समर्थसूत्रे भाष्ये एकं वार्तिकम् आख्यातम् इत्युक्ते तत्र क्रियाप्रधानं सविशेषणम् इत्युक्ते विशेषणसहितं विशेषणं नाम कारकम् अथवा क्रियाविशेषणमपि भवितुम् अर्हति तत्सर्वं विशेषणत्वेन एकं मुख्यं क्रियापदं परित्यज्य अन्यत् सर्वमपि विशेषणमेव भवति अतः सविशेषणं वाक्यम् इति लक्षणम् उक्तं सविशेषणम् इत्युक्ते तत्र साक्षात् भवितुम् अर्हति परम्परया वा भवितुम् अर्हति यथा साक्षात् इत्युक्ते त्वया शयितव्यम् इति तत्र क्रियापधानम् उक्तं सविशेषणं परम्परया इत्युक्ते नद्याः कूले तिष्ठति शालीनान्ते ओदनं दास्यामि इति वर्तते शालीनान्ते ओदनं दास्यामि अत्र शालीनाम् ओदनं तुभ्यं दास्यामि शालीनाम् इति विशेषणमस्ति अतः तस्यापि परम्परया तत्र क्रियायाम् अन्वयः यतोहि षष्ठ्याः साक्षात् अन्वयो नास्ति अतः परम्परया अपि तत्र अन्वयो भवति तदपि वाक्यमेव साक्षात् विशेषणम् इत्युक्ते सर्वमपि रामः ग्रामं गच्छति सर्वमपि विशेषणमेव भवति क्रियायाः अतः साक्षात् विशेषणानि तानि भवन्ति परम्परया विशेषणानि एतादृशानि भवन्ति इति एवमेव तत्रैव अग्रे वार्तिककारेण एव समर्थसूत्रे भाष्ये इतोपि एकं लक्षणम् उक्तम् आख्यातं साव्ययकारकविशेषणं सक्रियाविशेषणं च तत्र वाक्यमिति सक्रियाविशेषणं च इति अग्रे उच्यते साव्ययमित्यस्य उच्चैः पठति यतोहि तत्र वाक्ये किं किं भवति इति एतत् सर्वं विशदतया तत्र भाष्ये वार्तिककारेण प्रतिपादितं नाम क्रमेण आदौ आख्यातं सविशेषणं वाक्यमिति उक्तं सविशेषणम् इत्युक्ते तत्र किं किं भवितुं शक्यते इति चेत् अव्ययं भवितुं शक्यते कारकं भवितुं शक्यते कारकमपि तत्र विशेषणत्वेन भवितुं शक्यते क्रियापि विशेषणत्वेन भवितुं शक्यते एवं रूपेण एतत् सर्वं समुदितं तत्र वाक्यं भवति इति प्रतिपादयितुमेव क्रमेण एतादृशलक्षणानि तत्र वाक्यस्य प्रतिपादयति भाष्यकारः उच्चैः पठति इति तत्र अव्ययमपि विशेषणत्वेन वर्तते एवं कारकं विशेषणत्वेन वर्तते ओदनं पचति इत्यत्र सकारकविशेषणं यथा मृदुविशदम् ओदनं पचति मृदुविशदम् इति तत्र ओदनस्य विशेषणम् अथवा मृदु पचति इति क्रियायाः विशेषणं वक्तुं शक्यते यथा सुष्ठु पचति दुष्टु पचति एवं रूपेण क्रियाविशेषणमपि तत्र वाक्यं भवति अतः साव्ययकारकविशेषणं सक्रियाविशेषणं च तत्र आख्यातं वाक्यं भवति इति प्रतिपादितम् एवमेव वैयाकरणभूषणसारेऽपि वाक्यस्फोटनिरूपणावसरे वाक्यस्फोटेति निष्कर्षः तिष्ठति इति मतस्थितिः इति तत्र हरेव इत्यादौ पृथक्तया पदस्य अवभासो न भवति इति कृत्वा वाक्यस्फोटस्य आरम्भः कृतः तत्र सुप्तिङन्तचयरूपं वाक्यं हरेव इति वाक्ये अभिन्नतया प्रतिपाद्य अखण्डवाक्यस्फोटः तत्र भूषणसारे प्रतिपाद्यते यतोहि हरे
अव इति वा हरे व इति वा। अतः तत्र हरेव इत्यनेनापि वाक्यत्वं तत्र बोध्यते। यतोहि हरेव इत्यपि वाक्यं हरे अव हे हरे अव रक्ष अवरक्षणादौ वर्तते। अतः एतदपि तत्र वाक्यमिति, यद्यपि साक्षात् वाक्यस्य लक्षणं न प्रतिपादितं, परन्तु तत् स्वरूपं तत्र वाक्यं कीदृशं भवति इति तत्र भूषणसारे प्रतिपादितं वर्तते। एवमेव परमलघुमञ्जूषायामपि वाक्यस्फोटः वस्तुतस्तु वाक्यस्फोटो वाक्यजातिस्फोट एव वावृत्त्याश्रयः। स्फोटः इति तत्र अष्टसु स्फोटेषु अखण्ड वाक्य स्फोटः तत्र प्रतिपादितः। सखण्ड वाक्यस्फोटः अखण्ड वाक्यस्फोटः इत्युक्ते अखण्ड वाक्यजातिस्फोटः इत्यर्थः। वाक्यस्फोटः नाम तत्र सखण्ड वाक्यस्फोटः, वाक्यजातिस्फोटः इत्युक्ते अखण्डः इति। स एव वस्तुतः स्फोटो भवति, स एव वस्तुतः शब्दः भवति इति तत्र वाक्ये अखण्डवाक्ये एव मञ्जूषायामपि तात्पर्यं प्रतिपादितम्। एवमेव तत्र लघुमञ्जूषायां परमलघुमञ्जूषायाः एव तत्र आशयः वस्तुतः अखण्डमेव वाक्यम्। अखण्डं कीदृशम् इत्युक्ते अपृथक् उपस्थितिजनकत्वम्। पृथक्तया इदं पदम् अयं वर्णः इति यथा उपस्थितिः न भवति, वर्णपदभेदः तत्र नास्ति, तादृशम् अखण्डमेव वाक्यं भवति इति तत्र मञ्जूषायां वाक्यस्य स्वरूपं वाक्यस्य लक्षणं केवलम् अखण्डमेव वाक्यम् इति उक्तम्। अखण्डत्वं तत्र अग्रे अपृथक् उपस्थिति बोधजनकत्वम् इति अग्रे प्रतिपादितम्। एवं रूपेण तत्र प्रतिपादितम्। अन्ततो गत्वा इदानीम् उपसंहरामि। तत्र विशिष्य भर्तृहरिणा वाक्यस्य विशदतया चर्चा कृता। एवं भाष्येऽपि समर्थसूत्रभाष्ये वाक्यलक्षणं साक्षात् उक्तम्। अन्यत्रापि तत्र वाक्यसटेः प्लुतौदात्तः वाक्य एवं रूपेण वाक्यशब्दः यद्यपि आयाति, तथापि साक्षात् समर्थसूत्रभाष्ये तत्र भाष्यकारेण वाक्यलक्षणं प्रतिपादितम्। एवञ्च सिद्धान्तस्तावत् कः इत्युक्ते एकतिङ् विशेष्यकं वाक्यम् इत्येव वैयाकरणानां सिद्धान्तो वर्तते। तत्र अन्यानि सर्वाण्यपि नाम क्रियाविशेषणानि भवन्तु अथवा नामपदानि भवन्तु अथवा क्रियापदानि, यथा पचति भवति इत्यत्र पचति इति विशेषणमस्ति, तानि सर्वाण्यपि विशेषणानि भवन्ति, परन्तु एकं क्रियापदं तत्र विशेष्यत्वेन भवति। अतः एकतिङ् विशेष्यकं वाक्यम् इति तत्र वैयाकरणानां सिद्धान्तो वर्तते। एवं क्रियाप्रधानं वाक्यम् अयमपि तात्पर्यविशेषः अस्माभिः ज्ञातुं शक्यः। अतः अन्यान् सर्वाण्यपि विशेषणानि इति प्रथमवाक्यस्यैव तत्र सारः अस्ति। एवञ्च अखण्डवाक्यजातिस्फोटः इति वैयाकरणानां सिद्धान्तो वर्तते इति तत्र उक्त्वा उपसंहरामि। एवञ्च तत्र वाक्यलक्षणं यद्यपि वाक्यलक्षणमिति एकः विषयः, पुनः तत्र वाक्यार्थः इति कश्चन अपरः विषयः। एवं मया केवलं वाक्यस्वरूपं वाक्यलक्षणमेव अत्र स्वीकृतं, यतोहि तत्र अभीप्सितः प्रदत्तः विषयः अस्ति व्याकरणशास्त्रानुसारं वाक्यविचारः। अतः इतोपि तत्र वाक्यार्थः स्वीकर्तुं शक्यते। पुनः वाक्यसौन्दर्यं कीदृशं भवति, यथा आहारपात्रं पात्रमाहार एवं रूपेण, अथवा उत्तमः रामः उत्तमतया पचति, एवं उत्तमः रामः उत्तमं पचति, अथवा उत्तमः रामः उत्तमं ओदनं पचति। एवं रूपेण वाक्यसौन्दर्यविषयेपि इतोपि वक्तुं शक्यते, परन्तु तावत् तत्सर्वं मया न स्वीकृतं, यतोहि एकघण्टा कालः प्रदत्तः, तत्रापि मया 10 निमेषाः अधिकतया स्वीकृताः। अतः समयोल्लङ्घनम् अधिकं कृत्वा अहम् एतावदेव उक्त्वा विरमामि। धन्यवादः विशिष्य आचार्येभ्यः, नीलकण्ठमहाभागेभ्यः। अस्माकं ते गुरुतुल्याः भवन्ति, मार्गदर्शकाः भवन्ति। अतः भवतां कृते अहं हार्दान् प्रणामान् वितीर्य, एवमेव अत्र विराजमानाः ये सभ्याः सन्ति, श्रोतारः प्रेक्षकाः, तेपि सश्रद्धं मया यत्किमपि उक्तं प्रलपितं
तत्सर्वं भवद्भिः सम्यक्तया श्रुतमिति भवद्भ्यः अपि धन्यवादान् उक्त्वा विरमामि विस्तरात्। धन्यवादाः। धन्यवादाः धन्यवादाः उत्तमम् उत्तमं व्याख्यानं वक्तुं उचितं भवति वा न वा न जाने किन्तु तत्र श्रीमद्वाल्मीकिरामायणे भगवता श्रीरामेण उच्यते किल हनुमतः वाक्यानि श्रुत्वा भगवता श्रीरामचन्द्रेण उच्यते किल तथा अत्र किं वा वदामः भवताम् आशीर्वादः एव पर्याप्तः। भवतां व्याख्याने व्याकरणवेत्ता यदि भाषते तर्हि एवं भवति इति भवद्भिः इदानीं निरूपितम् अस्ति। सम्यक् सम्यक् तत्र वाक्यवाच्ययोः भेदः प्रथमं तावत् भवद्भिः दर्शितः, तदनन्तरं वैयाकरणसिद्धान्तकौमुद्यां, तदनन्तरं च वाक्यपदीये वाक्यं तत्र अष्टविधस्वरूपं, तदनन्तरं च लघुशब्देन्दुशेखरे एवञ्च समर्थसूत्रभाष्ये वैयाकरणभूषणसारे परमलघुमञ्जूषा लघुमञ्जूषा इत्यादि ग्रन्थेषु सर्वेष्वपि वाक्यस्य स्वरूपं यत् यत् प्रतिपादितम् अस्ति तत् सर्वम् अपि इदानीम् अस्माकं पुरतः उपस्थापितम् अस्ति। वयं सर्वेपि कृतकृत्याः अद्य भवतां वाक्यानि श्रुत्वा धन्यवादाः। यदि यः कोऽपि या कापि वा किमपि ज्ञातुमिच्छन्ति अस्माकं सुहृत्पक्षतः प्रष्टुं शक्नुवन्ति। सन्देहः अस्ति चेत् प्रष्टुं शक्नुवन्ति। किमर्थमिति चेत् अत्र केवलं यथा मित्रेण उक्तं केवलं स्वरूपम् एव, एकैकस्य कृते पुनः व्याख्यानं कर्तव्यमिति चेत् महान् समयः अपेक्ष्यते, किन्तु केवलम् अस्माकं प्रार्थनाम् अंगीकृत्य वाक्यस्य स्वरूपम् एवं भवति इति अत्र सम्यक्तया प्रतिपादितं शिवराम भट्ट महोदयेन। भरद्वाज, यदि यः कोऽपि यस् अस्तु अस्तु संतोष समापयामि। एतावत्पर्यन्तं वाक्यलक्षणमधिकृत्य एतावत्पर्यन्तम् इतोपि वाक्यविचारस्तु अत्यन्तगभीरः विषयः शास्त्रेषु विहितः वर्तते। तथापि महोदयेन उक्तरीत्या केवलं वाक्यलक्षण पर्यन्तमेव अद्य इतोपि वाक्यार्थविचारः एवं वाक्य सौन्दर्यम् इत्यादि विषयेषु वाक्यभेदाः इत्यादि विषयाः अनन्ताः भवन्ति। एते सर्वे विषयाः एकघण्टाकाले वक्तुं न शक्यते एव। तथापि एकघण्टावधौ यतोहि अत्यन्तगभीराः अत्यन्तक्लिष्टाः एते विषयाः, एतान् विषयान् सरलया शैल्या, यतोहि शास्त्रमित्युक्ते एव किञ्चित् काठिन्यं भवत्येव सरलतया, तथापि कठिनं विषयम् अधिकृत्य इतोपि ग्रन्थान्तरप्रमाणि, यतोहि तैः एते व्याकरणज्ञाः इति कृत्वा व्याकरणशास्त्रग्रन्थाः अधीताः, व्याकरणशास्त्रतम अधीतविषयाः ये सन्ति ते सर्वेपि विषयाः, यतोहि वयं नाम सामान्यतया लघुशब्देन्दुशेखरम् एवं परमलघुमञ्जूषा इत्यादि ग्रन्थान् सर्वे पठितुं न शक्नुवन्ति एव। तथापि तादृशग्रन्था प्रामाण्येन वाक्यस्य स्वरूपं सम्यक् प्रतिपादितवन्तः एते महाशयाः। एतेभ्यः संस्कृतपरिषत् पक्षतः सभापक्षतश्च मत्पक्षतश्च अहं हृदयपूर्वकं कार्तज्ञं विनिवेदयामि। एवमेव अत्र सभायां समुपस्थितेः इतोहि भवता छात्राः अपि अनेके वर्तन्ते इति इतोपि सर्वेभ्यः संस्कृतविद्वद्भ्यः छात्रेभ्यः संस्कृत अनुरागिभ्यः अपि धन्यवादान् वितरामि। एवं श्वः एवं यथासमये 11वादने पुनः व्याख्यानं भविष्यति। आह्वानपत्रिका द्वारा अहं सूचयिष्यामि। सर्वे यथासमये आगच्छन्तु इति सर्वान् प्रार्थये शान्तिमन्त्रेण सभामिमां समापयामः। उत्तमः प्रकल्पः।
अभिनन्दनीयः धन्यवादाः अवश्यम्। धन्यवादाः महान् प्रमोदः शिवराम भट्ट भवतां दर्शनेन एवम् उत्साहः वर्धते मयि वक्तुं न शक्नोमि महान् प्रमोदः साक्षात् कर्तुम् इच्छामः यस् मिलामः एकवारं मिलामः धन्यवादः सर सुखिनः सर्वे सन्तु निरामयाः रामयाः सर्वे सर्वे भद्राणि भद्राणि पश्यन्तु पश्यन्तु मा मा कश्चित् कश्चित् दुःखभाग् दुःखभाग् भवेत्। भवेत्। ॐ ॐ शान्ति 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 शान्तिः शान्तिः। नमस्ते धन्यवादः। अस्तु धन्यवादाः मिलामः पुनर्मिलामः अवश्यं धन्यवादः आचार्य हा, हा, सन्तोष महोदय धन्यवादः हा, नमस्ते हा। धन्यवाद आचार्य प्रणमामि धन्यवादाः राम राम सर्वेभ्यः